त्वा सवितुः सवितुः प्रसवे प्रसवेश्विनोः प्रसव इति प्रसवे अश्विनोर्बाहुभ्याम् बाहुभ्याम् पूष्णः बाहुभ्यामिति बाहुभ्याम् पूष्णो हस्ताभ्याम् हस्ताभ्यामा आदरे दरेभिः अभ्रिरसि असि नारिः नारिरसि असि परिलिखितम् परिलिखितम् रक्षः परिलिखितमिति परिलिखितम् रक्षः परिलिखिताः परिलिखिता अरादयः परिलिखिता इति परिलिखिताः अरादय इदमहम् अहम् रक्षसः रक्षसो ग्रीवाः ग्रीवा अभिगृह्णामि गृह्णाभियः योऽस्मान् अस्मान् द्वेष्टि द्वेष्टियम् यञ्च च वयम् वयम् विष्मः विष्म इदमस्य अस्य ग्रीवाः ग्रीवा अभिगृह्णामि गृह्णामि दिवे दिवे त्वान्तरिक्षाय अन्तरिक्षाय त्वा पृथिव्यै पृथिव्यै त्वा शुन्धताम् शुन्धताम् लोकः लोकः पितृषदनः पितृषदनो यवः पितृषदन इति पितृसदनः यवोऽसि असि यवय यवयास्मद् अस्मद्वेषः द्वेषो यवय यवयारादीः अरादीः पितॄणाम् पितॄणागुम् सदनम् सदनमसि अस्युत् उद्दिवम् दिवग्रस्तभान स्तभाना आन्तरिक्षम् अन्तरिक्षम् प्रणपृथिवी पृथिवीम् दृगुंह दृगुंहद्युदानः द्युदानस्त्वा मारुतः मारुतो विनोदो विनोदो मित्रावरुणयोः मित्रावरुणयोर्ध्रुवेण मित्रावरुणयोरिति मित्रावरुणयोः ध्रुवेण धर्मणा धर्मणा ब्रह्मवनिम् ब्रह्मवनिम् त्वा ब्रह्मवनिमिति ब्रह्मवनिम् त्वा क्षत्रवनिम् क्षत्रवनिम् सुप्रजावनिम् क्षत्रवनिमिति क्षत्रवनिम् सुप्रजावनिगुम् रायस्पोषवनिम् सुप्रजावनिमिति सुप्रजावनिम् रायस्पोषवनिम् परि रायस्पोषवनिमिति रायस्पोषवनिम् पर्यूहामि ऊहामि ब्रह्म ब्रह्म दृगुंह दृगुंह क्षत्र क्षत्रम् दृगुंह दृगुंह प्रजा प्रजाम् दृगुंह प्रजामिति प्रजा दृगुंह रायः रायस्पोषम् पोषम् दृगुंह दृगुंह घृतेन घृतेन द्यावा पृथिवी द्यावा पृथिवी द्यावा पृथिवी इति द्यावा पृथिवी आपृणेथा प्रणेथामिन्द्रस्य इन्द्रस्य सदः सदोऽसि असि विश्वजनस्य विश्वजनस्य छाया विश्वजनस्येति विश्वजनस्य छाया परित्वा गिर्वणः गिर्वणो गिरः गिर इमा भवन्तो विश्वतः विश्वतो वृद्धायुम् वृद्धायुमनो वृद्धायुमिति वृद्धायुम् अनुवृद्धयः वृद्धयो जुष्टाः जुष्टा भवन्तो जुष्टयः जुष्टय
इन्द्रस्य स्योः स्योरसि असीन्द्रस्य इन्द्रस्य ध्रुवम् ध्रुवमसि अस्यैन्द्र ऐन्द्रमसि असीन्द्राय इन्द्राय त्वा वेदित्वा रक्षोहणो बलगहनः रक्षोहण इति रक्षोहनः बलगहनो वैष्णवान् बलगहन इति बलगहनः वैष्णवान् खनामि खनामीदम् इदमहम् अहं तं बलगम् बलगमुत् बलगमिति बलगम् उद्भवामि भवामियम् यन्नः नः समानः समानोऽयम् यमसमानः असमानो निचखान निचखानेदम् निचखानेति निचखान इदमेनम् एकमधरम् अधरम् करोमि करोमि यः यो नः नः समानः समानो यः यो समानः असमानो राधीयति अराधीयति गायत्रेण गायत्रेण छन्दसा छन्दसा बबाढः अवबाढो बलगः अवबाढ इत्यवबाढः बलगः किम् बलग इति बलगः किमत्र अत्र भद्रम् भद्रम् तद् तौ नौ सह सह विराट् विराडसि विराडिति विराट् असि सपत्नः सपत्नः सम्राट् सपत्रहेति सपत्नः सम्राडसि सम्राडिति सम्राट् असि भ्रातृव्यः भ्रातृव्यः स्वराट् भ्रातृव्यहेति भ्रातृव्यः स्वराडसि स्वराडिति स्वराट् अस्यभिमादिः अभिमादिः विश्वाराट् अभिमादिहेत्यभिमादिः विश्वाराडसि विश्वाराडिति विश्वाराट् अधिविश्वासा विश्वासान्नाष्ट्राणा माष्ट्राणागो हन्ता हन्ता रक्षोहणः रक्षोहणो बलगहनः रक्षोहण इति रक्षोहणः बलगहनः बलगहन इति बलगहनः प्रोक्ष्यामि वक्ष्यामि वैष्णवान् वैष्णवान् रक्षोहणः रक्षोहणो बलगहनः रक्षोहण इति रक्षोहणः बलगहनो वा बलगहन इति बलगहनः अवनयामि नयामि वैष्णवान् वैष्णवान् यवः यवोऽसि असि यवय यवयास्मत् अस्मद्वेषः द्वेषो यवय यवयारातीः अरातीरक्षोहणः रक्षोहणो बलगहनः रक्षोहण इति रक्षोहणः बलगहनो वा बलगहन इति बलगहनः अवस्तृणामि तृणामि वैष्णवान् वैष्णवान् रक्षोहणः रक्षोहणो बलगहनः रक्षोहण इति रक्षोहणः बलगहनोभि बलगहन इति बलगहनः अभिजुहोमि जुहोमि वैष्णवान् वैष्णवान् रक्षोहणौ रक्षोहणौ बलगहनौ रक्षोहणाविधि रक्षोहणौ बलगहनामुप बलगहनाविधि बलगहनौ उपदधामि दधामि वैष्णवी वैष्णवी रक्षोहणौ वैष्णवी इति वैष्णवी रक्षोहणौ बलगहनौ रक्षोहणाविधि रक्षोहणौ बलगहनौ परि बलगहनाविधि बलगहनौ पर्यूहामि ऊहामि वैष्णवी वैष्णवी रक्षोहणौ वैष्णवी इति वैष्णवी रक्षोहणौ बलगहनौ
रक्षोहनाविधिरक्षः हनौ वलगहनौ परि वलगहनाविधिवलगहनौ परिस्तृणामि तृणामि वैष्णवी वैष्णवी रक्षोहनौ वैष्णवी इति वैष्णवी रक्षोहनौ वलगहनौ रक्षोहनाविधि रक्षः हनौ वलगहनौ वैष्णवी वलगहनाविधि वलगहनौ वैष्णवी बृहन् वैष्णवी इति वैष्णवी बृहन्नसि असि बृहद्रावा बृहद्रावा बृहती बृहद्रावेति बृहद्रावा बृहतीमिन्द्राय इन्द्राय वाचम् वाचम् वद वदेति वद विभोरसि विभोरिति विभोः असि प्रवाहणः प्रवाहणो वह्निः प्रवाहण इति प्रवाहनः वह्निरसि असि हव्यवाहनः हव्यवाहनश्वात्रः हव्यवाहन इति हव्यवाहनः स्वात्रोऽसि असि प्रजेताः प्रजेतास्तुतः प्रजेता इति प्रजेताः स्तुतोऽसि असि विश्ववेदाः विश्ववेदा ऋषिः विश्ववेदा इति विश्ववेदाः उषिरसि असि कविः कविरन्धारिः अन्धारिरसि असि बम्भारिः बम्भारिरवस्युः अवस्युरसि असि दुवस्वान् दुवस्वान् शुन्ध्योः शुन्ध्योरसि असि मार्जालीयः मार्जालीयः सम्राट् सम्राडसि सम्राडिति सम्राट् असि कृशानुः कृशानुः परिषद्यः कृशानुरिति कृशानुः परिषद्योऽसि परिषद्य इति परिषद्यः असि पवमानः पवमानः प्रतक्वा प्रतक्वासि प्रतक्वेति प्रतक्वा असि नभस्वान् नभस्वान् असंमृष्टः असंमृष्टोऽसि असंमृष्ट इत्यसंमृष्टः असि हव्यसोदः हव्यसोदर्तधामा हव्यसोद इति हव्यसोदः ऋतधामासि ऋतधामेत्युतधामा असि सुवर्ज्योतिः सुवर्ज्योतिर्ब्रह्मज्योतिः सुवर्ज्योतिरिति सुवः ज्योतिः ब्रह्मज्योतिरसि ब्रह्मज्योतिरिति ब्रह्मज्योतिः असि सुवर्धामा सुवर्धामाजः सुवर्धामेति सुवः धामा अजोऽसि अस्येकपाद एकपादहिः एकपादित्येकपाद अहिरसि असि बुद्धियः बुद्धियो रौद्रेण रौद्रेणानीकेन अनीकेन पाहि पाहि माग्ने अग्ने पिबृहि पिबृहि मामा हिगंसीः हिगंसीरिति हिगंसीः स्वगंसो सोमतनोगृभ्यः तनोगृभ्यो द्वेषोभ्यः तनोगृभ्य इति तनोगृभ्यः द्वेषोभ्योऽन्यकृतेभ्यः द्वेषोभ्य इति द्वेषोभ्यः अन्यकृतेभ्य उरु अन्यकृतेभ्य इत्यन्यकृतेभ्यः पुरुषन्ता यन्तासि अधिवरोधम् वरोधभ्यः स्वाहा स्वाहा जुषाणः जुषाणो अप्तुः अप्तुराज्यस्य आज्यस्य वेदो वेदो स्वाहा स्वाहायम् अयन्नः नो अग्निः अग्निर्वरिवः परिवः कृणोतु कृणोद्वयम् अयम् मृधः मृधः पुरः
येदु येदु प्रभिन्दन् प्रभिन्दन्निति प्रभिन्दन् अयगुं शत्रून् शत्रून् जयतु जयतु जर्हृषाणः जर्हृषाणोऽयम् अयम् वाजम् वाजम् जयतु जयतु वाजसातौ वाजसाताविति वाजसातौ पुरुविष्णो विष्णो विष्णो इति विष्णो विक्रमस्व क्रमस्वोरु उरुक्षयाय क्षयाय नः कृधि कृधीति कृधि घृतम् घृतयोने घृतयोने पिब घृतयोन इति घृतयोने पिब प्रयज्ञपतिम् प्रप्रेति प्र यज्ञपतिन्दिर यज्ञपतिमिति यज्ञपतिम् तिरेति तिर सोमो जिगाति जिगाति धातुवित् धातुविद्देवानाम् धातुविदिति धातुवित् देवानामेति एति निष्कृतम् निष्कृतमृतस्य निष्कृतमिति निःकृतम् मृतस्य योनिम् योनिमासदम् आसदमदित्याः आसदमित्यासदम् अदित्याः सदः सदोऽसि अस्य दित्याः अदित्याः सदः सदा आसीद सीदैषः एषवः ओ देव देव सवितः सवितः सोमः सोमस्ताम् तगम् रक्षध्वम् रक्षध्वम् मा वः वो दभते दभते तत् एतद्वम् त्वम् सोम सोमदेवः देवो देवान् देवानुपागाः अगा इदम् इदमहम् अहम् मनुष्यः मनुष्यो मनुष्यान् मनुष्यान् सह सह प्रजया प्रजया सह प्रजयेति प्रजया सह रायः रायस्पोषेण पोषेण नमः नमो देवेभ्यः देवेभ्यः स्वधा स्वधा पितृभ्यः सदेति स्वाहा पितृभ्य इदम् पितृभ्य इति पितृभ्यः इदमहम् अहन्निः निर्वरुणस्य वरुणस्य पाशात् पाशात् सुवः सुवरभि अभिवि विख्येषम् खेषम् वैश्वानरम् वैश्वानरम् ज्योतिः ज्योतिरग्ने अग्ने प्रतपते प्रतपते त्वम् प्रतपत इति प्रतपते त्वम् व्रतानाम् व्रतानाम् व्रतपतिः व्रतपतिरसि व्रतपतिरिति व्रतपतिः असि या मम मम तनोः तनोस्त्वयि त्वय्यभूत् अभूदियम् इयगुम् सा मयि मयि या तव तव तनोः तनोर्मयि मय्यभूत् अभूदेषा एषा सा त्वयि त्वयि यथा यथम् यथा यथन्नौ यथा यथमिति यथा यथम् नौ व्रतपते व्रतपते व्रतिनोः व्रतपत इति व्रतपते व्रतिनोर्व्रतानि व्रतानीति व्रतानि अत्यन्यान् अन्यानगाम् अगान्न नान्यान् अन्यानुपाराम् अगामर्वाग् अर्वात्वा त्वापरीः परैरविदम् अविदम् परः परो
देवः देवयज्ञाय इति देवयज्ञायै देवस्त्वा त्वा सविता सविता मध्वा मध्वा नक्तो अनक्तोषधे ओषधे त्रायस्व त्रायस्वैनम् येन स्वधिते स्वधिते मा स्वधित इति स्वाधिते मैनम् येन गंधिगंधिः इदंधिर्दिवम् दिवमग्रेण अग्रेण मालेखीः लेखीरन्तरिक्षम् अन्तरिक्षम् मध्येन मध्येन माहिगुंसीः हिगुंसीः पृथिव्या पृथिव्या सम्भव भव वनस्पते वनस्पते शतवर्षः शतवर्षो वि शतवर्ष इति शतवर्षः विरोह रोह सहस्रवर्षाः सहस्रवर्षा वि सहस्रवर्षा इति सहस्रवर्षाः विवयम् वयगं रुहेम रुहेमयम् यन्त्वा त्वायम् अयज्ञस्वधितिः स्वधितिस्तेति जानः स्वधितिरिति स्वाधितिः तेति जानः प्रणिनाय प्रणिनाय महते प्रणिनायेति प्रणिनाय महते सौभगाय सौभगायाच्छिन्नः अच्छिन्नो रायः रायः सुवीरः सुवीर इति सुवीरः पृथिव्यै त्वान्तरिक्षाय अन्तरिक्षाय त्वा दिवे दिवे त्वा शुन्धताम् शुन्धताम् लोकः लोकः पितृषदनः पितृषदनो यवः पितृषदन इति पितृसदनः यवोऽसि असि यवय यवयास्मत् अस्मद्वेषः द्वेषो यवय यवयारातीः अरातीः पितॄणागं सदनम् सदनमसि असि स्वावेशः स्वावेशोऽसि स्वावेश इति सो आवेशः अस्य ग्रेदाः अग्रेदा नेतॄणाम् अग्रेदा इत्यग्रेदाः नेतॄणाम् वनस्पतिः वनस्पतिरधि अधित्वा स्थास्यति स्थास्यति तस्य वित्तात् वित्तात् देवः देवस्त्वा त्वा सविता सविता मध्वा मध्वा नक्तो अनक्तो सुभिर्फलाभ्यः सुभिर्फलाभ्यस्त्वा सुभिर्फलाभ्य इति सुभिर्फलाभ्यः औषधीभ्यः ओषधीभ्य उद् ओषधीभ्य इत्योषधीभ्यः उद्दिवम् विरग्रस्तभान सभाना आन्तरिक्षम् अन्तरिक्षम् पृणपृथिवीम् पृथिवीमुपरेण उपरेण दृगंहते ते धामानि धामान्युष्मसि उष्मसि गमध्ये गमध्ये गावः गावो यत्र यत्र भूरिशृङ्गाः भूरिशृङ्गा अयासः भूरिशृङ्गा इति भूरिशृङ्गाः अयास इत्ययासः अत्राह आहतद् तदुरुगायस्य उरुगायस्य विष्णोः उरुगायस्येत्युरुगायस्य विष्णोः परमम् परमम् पदम् पदमव अवभाति भाति भूरेः भूरेरिति भूरेः विष्णोः कर्माणि कर्माणि पश्यत पश्यत यतः यतो व्रतानि व्रतानि पस्पशे पस्पश इति पस्पशे इन्द्रस्य युज्यः युज्यः सखा सखेति सखा तद्विष्णोः विष्णोः परमम्
परमं पदं पदगुं सदा सदा पश्यन्ति पश्यन्ति सूरयः सूरय इति सूरयः दिवीव इव चक्षुः चक्षुराततम् आततमित्याततम् ब्रह्मवनिम् त्वा ब्रह्मवनिमिति ब्रह्मवनिम् त्वा क्षत्रवनिम् क्षत्रवनिगुं सुप्रजावनिम् क्षत्रवनिमिति क्षत्रवनिम् सुप्रजावनिगुं रायस्पोषवनिम् सुप्रजावनिमिति सुप्रजावनिम् रायस्पोषवनिम् परि रायस्पोषवनिमिति रायस्पोषवनिम् पर्यूहामि ऊहामि ब्रह्म ब्रह्म दृगुम्भ दृगुम्भ क्षत्रम् क्षत्रम् दृगुम्भ दृगुम्भ प्रजाम् दृगुम्भ प्रजामिति प्रजाम् दृगुम्भ रायः रायस्पोषम् पोषम् दृगुम्भ दृगुम्भ परिवीः परिवीरसि परिवीरिति परिवीः असि परित्वा त्वा दैवीः दैवीर्विषः विशो ययन्ताम् परीमम् इमगुं रायः रायस्पोषः पोषो यजमानम् मनुष्या अन्तरिक्षस्य त्वा सानौ अवगूहामि गूहामीति गूहामि इषे त्वापवीः उपवीरसि उपवीरित्युपवीः अस्युपो देवान् त्वपो इत्युपो देवान् दैवीः दैवीर्विषः विषः प्रागुः अगुर्वह्निः वह्निरुषिजः उषिजो बृहस्पते धारया वसूनि हव्या ते स्वदन्तान् देवत्वष्टः रमद्वमस्नेर्जनित्रमसि असि वृषणौ स्थौर्वशी पर्वश्यसि अस्यायुः आयुरसि असि पुरूरवा घृतेनाक्ते वृषणम् अक्ते इत्यक्ते वृषणम् दधाथाम् गायत्रम् छन्दो नो अनुप्रजायस्व प्रेष्टुभम् जागतम् छन्दो नो अनुप्रजायस्व भवतन्नः नः समनसौ समोकसौ विधि समनसौ समोकसा परेपसौ समोकसा विधि समोकसौ अरेपसा विद्यरेपसौ मा यज्ञगुं हिगुं शिष्टम् मा यज्ञपतिम् जातवेदसौ यज्ञपतिमिति यज्ञपतिम् जातवेदसौ शिवौ जातवेदसाविति जातवेदसौ शिवौ भवतमद्य नः न इति नः अग्नावग्निः अग्निश्चरति प्रविष्ट ऋषीणाम् प्रविष्ट इति प्रविष्टः ऋषीणाम् पुत्रो अधिराजः अधिराज एषः अधिराज इत्यधिराजः एष इत्येषः स्वाहाकृत्य ब्रह्मणा स्वाहाकृत्येति स्वाहाकृत्य ब्रह्मणा ते जुहोमि मा देवानाम् मिथुया कः कर्भागधेयम्
भागमिति भागाधेयम् आददे दधर्तस्य कृतस्य त्वा देवहविः देवहविः पाशेन देवहविरिति देवहविः पाशेन आरभे रभे धर्षा मानुषानभ्यः अभ्यस्त्वा अभ्ययित्यतेभ्यः ओषधीभ्यः ओषधीभ्यगित्योषधीभ्यः प्रोक्ष्यामि उक्षाम्यपाम् अपाम् पेरुरसि असि स्वात्तम् चित्सदेवम् सदेवगम् हव्यम् सदेवमिति स देवम् हव्यमापः आपो देवी स्वदतैनम् येन कंसाम् सन्ते ते प्राणो वायुना प्राण इति प्राणः वायुना गच्छता कंसाम् संयजत्रैरङ्गानि साम् संयज्ञपतिः यज्ञपतिराशिषा यज्ञपतिरिति यज्ञपतिः आशिषा घृतेन आशिषेत्याशिषा घृतेनाक्तौ पशुन् रायेथाकुम् रेवतीर्यज्ञपतिम् प्रियधा यज्ञपतिमिति यज्ञपतिम् प्रियधा विशत प्रियधेति प्रियधा आविशत विशतोरो पुरोरन्तरिक्षुरो इत्युरो सजोर्देवेन सजोरिति सजोः देवेन वातेनास्य हविषस्मना यजसाम् समस्य अस्य तनुवा भव वर्षीयो वर्षीयसि यज्ञे यज्ञपतिम् धाः यज्ञपतिमिति यज्ञपतिम् पृथिव्याः संवृजः पाहि संवृज इति संवृजः पाहि नमस्ते आदानानर्वा आदानेत्यादान अनर्वा प्रेहि घृतस्य कुल्यामनो सह प्रजया सह प्रजयेति प्रजया सह रायस्पोषेणापः आपो देवीः शुद्धायुवः शुद्धायुव इति शुद्धायुवः यूयम् देवानुम् ऊर्ध्वम् शुद्धा वयम् परिवेष्टारः परिवेष्टा इति परिवेष्टारो वः परिवेष्टार इति परिवेष्टारः ओ भूयास्मेति भूयास्म वाक्ते ध्यायताम् प्राणस्ते प्राण इति प्राणः ध्यायताम् चक्षुस्ते ध्यायताम् श्रोत्रम् ते ध्यायताम् याते ते प्राणान् शुक् प्राणानिति प्राणान् शुक्
जगामया या चक्षुः चक्षुर्या या श्रोत्रम् श्रोत्रं यत्ते ते क्रूरं क्रूरं यदास्थितम् आस्थितं तत् आस्थितमित्यास्थितं तत्ते ता आप्यायतां ध्यायतां तत्ते तयेतेन एतेन शुन्धतान्नाभिः नाभिस्ते आप्यायतां प्यायतां पायुः पायुस्ते आप्यायतां प्यायतां शुद्धाः शुद्धाश्चरित्राः चरित्राः आभ्यः आभ्यैभ्यः समोषधेभ्यः ओषधेभ्यश्च ओषधेभ्यः पृथिव्यै पृथिव्यै अहोभ्यामोषधे अहोभ्यामित्यः ओषधे त्रायस्व त्रायस्वैनम् ये अग्रस्वधिते स्वधिते मा स्वधितगिति स्वाधिते मैनम् येन हिगुंसि रक्षसा रक्षसाम् भागः भागोऽसि असीदम् इदमः अहम् रक्षः रक्षोऽधमम् अधमन्तमः तमो नयामि नयामि यः योऽस्मान् अस्मान् वेष्टि वेष्टियम् यञ्च च वयम् विष्मः विष्म इदमेनम् एनमथमम् अथमन्तमः तमो नयामि नयामीशे इषे त्वा घृतेन द्यावा पृथिवी द्यावा पृथिवी इति द्यावा पृथिवी प्रोन्वाथामच्छिन्नः अच्छिन्नो रायः रायः सुवीरः सुवीर उरु सुवीर इति सुवीरः उर्वन्तरिक्षम् अन्तरिक्षमनु अन्विः वायो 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 इति वायो स्तोकानां स्वाहा स्वाहोर्ध्वनभसम् ऊर्ध्वनभसम् मारुतम् ऊर्ध्वनभसमित्योर्ध्वनभसम् मारुतम् गच्छतम् गच्छतमिति गच्छतम् श्रियकान्ताय कल्याणनिधये निधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्